व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अमलानः श्रीरमृतविशदैरंशभिप्लावयन्माम् आविर्भूयाद्दनकमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः सर्वेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। यथा भवन्तः जानन्ति यत् महाभाष्यस्य चतुर्थाध्यायस्य प्रथमपादस्य प्रथमाह्निकस्य तत्रापि अनुपसर्जनात् इति सूत्रस्य व्याख्यानं चलति। पूर्वदिने एतस्य सूत्रस्य विषये विचारः सञ्जातः यत् एतस्मिन् सूत्रे तत्र अनुपसर्जनात् सूत्रे अनुसर्जनात् इति सूत्रस्य अधिकारसूत्रस्य किमर्थं ग्रहणं वर्तते, किमेतस्य प्रयोजनमस्ति, तत्र प्रयोजनविषये उदाहरणं भाष्यकारेण दत्तमासीत्। बहुकुरुचरा मथुरा त्रिकुरुचरा मथुरा इत्यत्र, यतोहि अत्रापि बहुव्रीहि समासः। अनुसर्जनात् इत्युक्ते इति एतस्य प्रयोगः चेन्न क्रियते, अधिकारः न क्रियते, तर्हि अत्र टिड्ढाण इति सूत्रेण ङीपि सति बहुकुरुचरी प्रियकुरुचरी इति स्यात् टिदन्तान्तान् आदाय। यतोहि यत्र बहुकुरुचर शब्दः प्रियकुरुचर शब्दः उपसर्जनः भवति, अस्मात् हेतोः अनुसर इत्यस्य अधिकारसत्त्वात् अत्र उपसर्जनस्य विसर्जनात् टिदन्तान्तात् प्रातिपदिकात् अत्र ङी प्रत्ययः न भवति। एतस्मिन् विषये तत्र विचारः अग्रे भाष्यकारः कृतवान् यत् एतत् प्रयोजनं न भवितुमर्हति, यतोहि बहुकुरुचर शब्दात् प्रत्ययः विधीयते। तत्र कः प्रसंगः यद् बहुकुरुच शब्दात् स्यात् नै प्राप्नोति नार्थः प्रतिषेधेन। किं तात्पर्यम् एतस्य वर्तते? तस्मिन् विषये कैयटः एतस्य विषये तत्र सम्यक् व्याख्यानं कृतवान् यत् टिड्ढाणय इत्यत्र टित् प्रातिपदिकं गृह्यते। तत्र किञ्चित् साक्षात् टित् भवति, यथा नदट् चोरट्, तेन नदी चोरी इति रूपाणि भवन्ति। किञ्चित् तु अवयवटित्वद्वारेण भवति। अवैः यत्र टित्वम् अकिञ्चित्करं तत्र समुदायार्थं तद्विज्ञायते, यतोहि अवयवात् तु न भवितुमर्हति। अतः अवयवे तु यत्र टित्वं तत् अकिञ्चित्करं तत्र समुदायार्थं तद्विज्ञायते। स च अवः क्वचित् धातुष्टित् भवति, यथा अत्र स्तनन्धै अत्र एवं अत्र भवति, क्वचित् कृत भवति, यथा अत्र ल्युट् भवति। तो तत्र तं यं समुदायं यः अवयवः न व्यभिचरति तदर्थम् अवयवस्य टित्वम् इत्यभिप्रायेण अत्र कुरुचर शब्दात् अत्र उक्तं वर्तते। अतः अत्र प्रतिषेधस्य आवश्यकता न भवति। एवं रूपेण अत्र चिन्तनं कृतं वर्तते। तदा उच्यते तदन्त विधिना प्राप्नोति। यदा अनुसर्जनात् इति न उच्यते तदा तदन्त विधि स्यात्, तदन्त विधौ अत्र प्राप्स्यति टित्वात्। अतः उत्तरम् अत्र भाष्यकारः कथयति
अनुपसर्जन ग्रहणम अनर्थकम प्रातिपदिकेन तदंत विधि प्रतिषेधात्। तात्पर्यं किम्? अनुपसर्जनात् इति ग्रहणस्य मुख्यं प्रयोजनं वर्तते यत् केवलात् प्रातिपदिकादेव प्रत्ययः भवेत्, स च शब्दः प्रसप्त तच्च प्रातिपदिकं चेत् तादृशं न भवेत्, उपसर्जनं भवेत् चेत् तत्र न भवेत् इति अर्थः। तेन किं भवति? भवति इत्यत्र अत्र वितस्य इति सूत्रेण ङि प्रत्ययः भवति। अति भवति इत्यत्रापि भवति, महति इत्यत्र अति महति इत्यत्र तदन्त विधि सिद्धा भवति। किन्तु एतत् नैतत् अस्ति प्रयोजनम्। उक्तम् एतत् वर्णोऽपि उगित् प्रत्ययोऽपि उगित् प्रातिपदिकमपि उगित्, अर्थात् तत्र दोषः नास्ति। यतोहि वर्णोऽपि उगित् वर्तते, प्रत्ययोऽपि उगित् भवति, प्रातिपदिकमपि उगित् भवति। तर्हि अत्र उच्यते इदं तर्हि प्रयोजनं बहुधीवरी बहुपीवरी। अत्र बनोरच इति सूत्रेण ङि भवति, धीवन् इत्यत्र एवं पीवन् इत्यत्र, तेन बहुधीवरी बहुपीवरी इति भवति। उच्यते एतदपि प्रयोजनं नास्ति। कथम्? अत्रापि उक्तं रविधाने बहुव्रीहेः संख्यानं प्रतिषिद्धत्वात्, रविधाने बहुव्रीहेः संख्यानं कर्तव्यं प्रतिषिद्धत्वात् इत्युक्तं वर्तते तत्र। किं तात्पर्यम्? यतोहि बनोरच इत्यत्र वन्नन्तस्य प्रातिपदिकस्य ग्रहणात् तदन्त विधिः तत्र न भवति। अतः अत्र वन्नन्तात् बहुधीवर इत्यस्य ग्रहणात् अत्र प्रातिपदिकस्य ग्रहणादेव तदन्त विधिर्न भविष्यति। अतः अत्र एतदपि नास्ति प्रयोजनम् इत्युक्तौ अत्रापि रविधाने बहुव्रीहेः संख्यानं प्रतिषिद्धत्वात् इत्युक्तम्। अग्रे तावत् भाष्यकारः कथयति इदं तर्हि अतिधीवरी अतिपीवरी। अत्र दोष बहुधीवरी इत्यत्र भवति, किन्तु अतिधीवरी अतिधीवरी अतिपीवरी इत्यत्र वन्नन्तः यः अतिधीवन् शब्दः अतिपीवन् शब्दः वर्तते सः तत्र उपसर्जनः वर्तते। धीवानम् अतिक्रान्तः, क्रान्ता अतिधीवरी, पीवानम् अतिक्रान्ता अतिपीवरी, एवं रूपेण तत्र भवति। तदा उच्यते पूर्वसूत्रनिर्देशो वा पिशलमधीत इति। पूर्वसूत्रनिर्देशो वा पुनः अयं द्रष्टव्यः। पूर्वसूत्रे अप्रधानस्य उपसर्जनम् इति संज्ञा क्रियते इत्युक्तं वर्तते। अत्र पूर्वसूत्रे इत्युक्ते अत्र एतस्मिन् विषये अत्र उच्यते यत् अत्र विचारः अत्र सञ्जातः वर्तते यत् एतस्मिन् विषये यत् उपसर्जन संज्ञा कस्य भवति। तो उपसर्जन संज्ञा अत्र अप्रधानस्य उपसर्जन संज्ञा कृता वर्तते। यावत् यतेव अत्र उच्यते पूर्वसूत्र निर्देशो वा पुनः अयं द्रष्टव्यः। पूर्वसूत्रे प्रधानस्य उपसर्जन संज्ञा क्रियते यावत् ब्रूयात् प्रधानात् उत्पत्तव्यम् अप्रधानात् न इति तावत् अनुपसर्जनात् इति। तो अनेन ज्ञायते यत् यत् प्रधानं तत् अनुपसर्जनं, यत् अप्रधानं तत् उपसर्जनम्। एतस्य किं तात्पर्यम्? अत्र पूर्वसूत्र इति शब्देन अत्र पाणिनि व्याकरणस्य पूर्वसूत्रं न गृह्यते, अपितु
अत्र पूर्वाचार्य कृतम व्याकरणम उच्यते। पूर्व सूत्र अर्थात पूर्वाचार्य कृत सूत्र इत्यर्थः। अतएव अत्र कैयटः कथयति पूर्व सूत्र शब्देन पूर्वाचार्य कृतम व्याकरणम उच्यते आपिशलिना प्रोक्तम यश्च इत्यण्। तत्र सूत्रं वर्तते आपिशले यश्च इति सूत्रं, तेन अण् प्रत्ययः भवति। एवं तात्पर्यम्। तो पूर्वसूत्र निर्देशो वा पुनरयं द्रष्टव्यः इत्यत्र पूर्वसूत्र इति शब्देन अत्र पूर्वाचार्य अर्थात आपिशल आचार्यस्य यत् सूत्रं तत्सूत्रे अप्रधानस्य उपसर्जन इति संज्ञा कृता वर्तते। यावत् ब्रूयात् प्रधानात् उत्पत्तव्यम्। यत्किमपि विधानं भवति तत् प्रधानादेव भवति, अप्रधानात् न भवति इत्यर्थः। अप्रधानात् न इति तावत् अनुसर्जनात्, तो अनुसर्जनादेव, तो हि प्रधानमेव अनुसर्जनम्, अप्रधानम् उपसर्जनम्। अतः अनुसर्जनात् इति कथनस्य आशयः वर्तते। प्रश्नः भवति किं प्रयोजनम् एतस्य? यथा आपिशलम् अधीते ब्राह्मणी आपिशला ब्राह्मणी इति भवति। अत्र अणप्रत्ययान्तात् अत्र ईकारः अर्थात् गीत् प्रत्ययः न भवेत्, आपिशली इति न स्यात्। यतोहि अत्र अपिशल इति शब्द, आपिशलस्य प्रत्ययः पुमान् आपिशलः। अय आपिशलेन प्रोक्तम् आपिशलम् शास्त्रम् इति मन्तव्यं तावत्। आपिशलम् अधीते अर्थात् आपिशलेन प्रोक्तं यत् शास्त्रं तदधीते इत्यर्थः। व्याकरणशास्त्रम् आपिशल प्रोक्तं यद् व्याकरणशास्त्रं तम् अधीते। आपिशल शब्दः अण्णन्तः वर्तते। तो आपिशलम् अधीते काचन ब्राह्मणी, तत्र टापिसति आपिशला ब्राह्मणी इति भवति। अतः अत्र यद्यपि आपिशल शब्दः अणप्रत्ययान्तः, तेन अणन्त्वा टिड्ढाण् इति सूत्रेण अत्र गीप् करणीयं वर्तते। किन्तु अत्र आपिशल शब्दः अप्रधानं भवति, अप्रधानत्वात् उपसर्जनं वर्तते। अतः अस्मात् आपिशल शब्दात् टिड्ढाण् इति सूत्रेण अत्र ङीप् प्रत्ययः न भवति इत्यर्थः। इति कथनस्य असरणन्तात् ईकारः मा भूत् इति एवं रूपेण भाष्यकारेण अत्र समाहितम्। अग्रे तावत् विचारः भवति अथ अनुपसर्जनात् इत्युच्यमाने कस्मादेव अत्र न भवति। भवतु नाम भवतः कथनम् उचितं वर्तते यत् उपसर्जनं तत् अप्रधानं, यत् अनुपसर्जनं तत् प्रधानम् इति पूर्वाचार्याणां तत्र कथनं वर्तते। अतः अत्र अनुसर्जनात् इति ग्रहणेपि तत्र दोषः नास्ति इति वक्तुं शक्यते भवतः। किन्तु अनुसर्जनात् यदा एवम् उच्यते तदा अत्र दोषः कथं न भवति? तत्र अनुसर्जनम् इति मत्वा तत्र दोषः स्यात्। उच्यते अण्णन्तं हेतत् अनुपसर्जनम्। अण्णन्तं यद् एतत् तत् अनुसर्जनं वर्तते। अनुसर्जनात् अत्र तु गीप् स्यात्, तेन आपिशली ब्राह्मणी इति भवितुमर्हेत् इति प्रश्नः। उच्यते अण्णन्तं हि एतत् अनुपसर्जनम्, नानुपसर्जन ग्रहणेन अण्णन्तं विशेष्यते। अत्र अनुसर्जन ग्रहणेन अण्णन्तं तत्र न विशेष्यते। अत्र तु वर्तते अण्णन्तात् अनुपसर्जनात् इति कथनं तस्य वर्तते। टिदन्तात् अनुसर्जनात्, टिदन्तात् अनुसर्जनात्, अण्णन्तात् अनुसर्जनात्। अर्थात अण्णन्तं यत् वर्तते तस्य विशेषणम् अनुपसर्जनम् इति नास्ति, अपि तु अनुसर्जनात् इत्यस्य विशेषणम् अण्णन्तं वर्तते। अतः अण्णन्तं यत् अनुपसर्जनं तस्मात्
अण्णन्तात् अनुपसर्जनात् अत्र प्रत्ययः भवति एवं रूपेण तत्र कल्पनीयं भवति। किं तर्हि अणेव विशेष्यते, अणेव तत्र अणेव अण यो अनुपसर्जनम यत अण यह अण प्रत्ययः अनुसर्जनम वर्तते तस्मात् अण्णन्तात् एव रूपेण कल्पनीयम्। अत्र प्रोक्तार्थस्य उपसर्जनात् अर्थद्वारेण अण प्रत्ययः अत्र उपसर्जनं वर्तते। अतः अत्र एतस्य प्रत्ययस्य उपसर्जनत्वात् अण्णन्तम् अपि उपसर्जनं तेन अत्र कार्यं न भवति। तेन शापि शल इति शब्दात् अत्र सोपसर्जनस्य तत्र सत्वात् उपसर्जनस्य सत्वात् अत्र ङीप् प्रत्ययः न भवति इत्यर्थः। अतएव अत्र उच्यते अणेव विशेष्यते, अण यो अनुपसर्जनम् अत्र अनुपसर्जनं नास्ति अपितु उपसर्जनं वर्तते कृत्वा अत्र कार्यं न जायते। अग्रे तावत् विचारः भवति जाति शब्देभ्यः स्तुति प्रसंगः। जातिवाचकाः ये शब्दाः वर्तन्ते जाति शब्देभ्यस्तु अति प्रसंगः भवति। यथा अवंती, कुंती, गांधारी एते अत्र जाति शब्दाः। कथम एते जाति शब्दाः वर्तन्ते इति विषयेऽपि तेभ्यो अवंती अवन्तेः अपत्यम स्त्री इति विग्रहे अत्र वृद्धेत् कोसलाजादा यं इति सूत्रेण अत्र यं प्रत्ययः भवति। अनन्तरं स्त्रियाम् अवन्ति कुन्ति कुरुभ्यश्च इति सूत्रेण तस्य प्रत्ययस्य लुकि सति ङीपि कृते अवन्ति कुन्ति गान्धारी इति रूपाणि अत्र सिद्ध्यन्ति। एवमेव अत्र वृद्धेत् कोसलाजादाज्ञं इति सूत्रेण सर्वत्र ञं प्रत्ययः अवन्ति इत्यत्रापि कुन्ति इत्यत्रापि गान्धारी इत्यत्रापि सर्वत्र अत्र साल्वेय तत्र कुस्त्रियाम् अवन्ति कुन्ति कुरुभ्यश्च इति सूत्रेण अत्र लोपः भवति। गान्धारी इत्यत्र तु गान्धारेः अपत्यं स्त्री, गान्धारेः अपत्यं स्त्री एवं तत्र वर्तते। अत्र साल्वेय गान्धारी भ्यश्च इति सूत्रेण अतश्च इति लुग् भवति। अत्र प्रत्ययार्थं प्रति प्रकृत्यर्थोपसर्जनत्वात् इतो मनुष्यजाते इति सूत्रेण अत्र ङी प्रत्ययः भवति। तेन अत्र न कश्चन दोषः तथा भवितुम् अर्हति इति रूपेण अत्र प्रतिपादितम्। अग्रे तावत् अनेन किम् आयातम्? यद्यपि एते जाति शब्दाः वर्तन्ते तो जाति शब्देभ्यः अत्रापि अतिप्रसंगः स्यात् इति प्रश्नः। इति विषये अत्र उच्यते सिद्धं तु जातेः अनुपसर्जनत्वात्। एतत् सिद्धं कथम्? अनुसर्जनात् इत्युच्यते न च जातिः उपसर्जनम्, जातिः अत्र उपसर्जनं नास्ति इति कृत्वा अत्र कार्यं भवितुम् अर्हति। उच्यते एतदपि नास्ति प्रयोजनम्। एतत् प्रयोजनं भवता उक्तं तदपि प्रयोजनं भवितुम् अर्हति। कथं? स्त्रियाम् इति वर्तते तेन अणं विशेषयिष्यामः स्त्रियां यो अणविहितः इति तस्मात् कार्यं भवति एवं रूपेण अत्र विशेषणं भवति। यदुक्तं सूत्रनिर्देश इव इति तद् भाष्यकारः प्रत्याचष्टे स्त्रियां यः अण अर्थात् आपिशलि शब्दात् तु यः अण सः प्रोक्तार्थे अण प्रत्ययः न तु स्त्र्यर्थे विहितः वर्तते। अतः तस्य ग्रहणम् अत्र न भवति। प्रोक्तार्थे विहितः अण तत्र उपसर्जनः भवति किन्तु यः अण साक्षात् स्त्री प्रत्यय स्त्री बोधका शब्दात् विहितः स अनुपसर्जन अण प्रत्ययः भवति। तो एतदपि नास्ति स्त्रियाम् इति वर्तते तेन अणं विशेषे स्त्रियां यो अण विहितः एवं रूपेण परिकल्पना क्रियते। स्त्रियाम् अपि शल शब्दात् अत्र प्रोक्तार्थे अण प्रत्ययः न तु स्त्रियां विहितः तत्र कार्यं न भवति।
एवमपि काशकृत्स्निना प्रोक्ता मीमांसा काशकृत्स्नी काशकृत्स्नीम अधीते काशकृत्स्ना ब्राह्मणी अत्रापि प्राप्नोति यदा इत्थम उच्यते काशकृत्स्निना प्रोक्ता मीमांसा काशकृत्स्नी अत्र तु अण् प्रत्ययः वर्तते एवं काशकृत्स्नम अधीते काशकृत्स्ना ब्राह्मणी अत्रापि प्राप्नोति उच्यते अत्र विषये नैष दोषः अध्येत्याम् अभिधेयायाम् अणः ईकारेण भवितव्यम् यदा अध्येत्री इत्यर्थः अभिधेयः वर्तते तो अध्येत्याम् अभिधेयायाम् अणः ईकारेण भवितव्यम् अर्थात अणन्तात् तत्र ङि प्रत्ययः करणीयः यश्च अत्र अध्येत्याम् अभिधेयायाम् अण उक्तः यश्च अत्र अध्येत्याम् अभिधेयायाम् अण कथितः वर्तते तस्य लोपः भवति तस्य लोपः भवति यश्च श्रूयते उत्पन्नः तस्मात् ईकारः इति कृत्वा पुनर्न भविष्यति यश्च श्रूयते तत्र श्रवणं यस्य भवति उत्पन्नः वर्तते तस्मात् ईकारः भवति इति कृत्वा पुनर्न भविष्यति पुनः तत्र कार्यं न जायते किमे तस्य भाष्यस्य तात्पर्यम् इति विषये अत्र नागेशभट्टः किञ्चित् स्वरीत्या अत्र विचारयति सः कथयति यत् अध्येत्याम् अभिधेयायाम् इति प्रतीकमादाय वदति स एवं च शिष्यमाणं लुप्यमानार्थान् निष्क्रियते एवं रूपेण अत्र उच्यते यत् अत्र एवमस्ति अर्थभेदेन लक्ष्यभेदात् प्रोक्तागत स्त्रीत्वे उत्पन्नेपि अध्येत्रीगत स्त्रीत्वे अत्र स्यात् अर्थात पूर्वगत स्त्रीत्वे यथा भवति तदेव अध्येत्रीगत स्त्रीत्वेपि स्यात् अतएव चित्रायां जाता चित्रा इति पुनः टाप इति यस्य कथनस्य तात्पर्यं तत् अपास्तं भवति प्रोक्तागत स्त्रीत्वे पुनः आपादितस्य ङीपः उत्पन्नः इत्यादिना वर्णात् प्रोक्तागत स्त्रीत्वे पुनरादित्यस्य निषिध्यते एवं रूपेण अत्र कथनस्य आशयः वर्तते अग्रे तत्र उच्यते इदं तर्हि प्रयोजनम् प्रधानेन तदन्त्रिविधिर् यसा स्यात् प्रधानेन यत्र प्रधानेन तदन्त्रिविधिर् स्यात् अन्यत्र न भवति यथा कुम्भकारी नगरकारी कुंभम करोति या नगरम करोति या एवं भूता काचन स्त्री वर्तते तत् विषय किमुच्यते तदा उच्यते प्रधाने तदंत्र विधि कुंभकारी कुंभम करोति इति कुंभकारी अत्र अण प्रत्ययः साक्षात् वर्तते नगरकारी इत्यत्रापि साक्षात् अण प्रत्ययः वर्तते स्त्रीत्वविवक्षाम् अत्र ङि एवं अत्र विचार संजाता कुंभ करोति कुंभकारी गगनं करोति गगनकारी एवं तत्र कार्यं जायते अग्रे तत्र उच्यते भाष्यकारेण अत्र हि प्रत्ययग्रहणे यस्मात् स तदादेर्ग्रहणं भवति प्रत्ययग्रहणे यस्मात् सविता तदादेः तदन्तस्य ग्रहणम् इति परिभाषया अत्र संपूर्णस्य कुंभकार शब्दस्य नगरकार शब्दस्य ग्रहणं भवति तत्र अणन्तात् ङीपि कृते कुंभकारी नगरकारी इति रूपाणि सिद्ध्यन्ति अत्र प्रत्ययग्रहणे यस्मात् सभि तदादेर् ग्रहणं भवति इति अवयवात् उत्पत्तिः प्राप्नोति इति कथनस्य भाष्यकारस्य आशयः एतस्मिन् विषये नागेश काय्यटः अत्र प्रतिपादयति प्रधानेन तदन्त विधि ज्ञापनार्थम् इदम् इत्यर्थः प्रधानेन तदन्त विधि भवितुम् अर्हति
ननु अमहत्पूर्वा इति ज्ञाप्तेपि असौ एवं तर्हि ज्ञापकात् यथा प्रधानेन भवति एवं उत्सर्जनतेपि स्यात् इति सर्वथा अयं योगः कर्तव्यः। किं नाम अर्थात प्रधाने तदन्त विधि ज्ञापनार्थं प्रधाने तदन्त विधिर्भवतु अन्यत्र न भवतु। तत्र प्रश्नः भवतु अमहत्पूर्वा इति ज्ञापितः असौ यत् तदन्त प्रधाने तदन्त विधि अत्र एवं करणीयम्। एवं तर्हि ज्ञापकात् यथा प्रधानेन भवति एवं उपसर्जनेऽपि स्यात् सर्वथा अयं योगः कर्तव्यः। भाष्यकारेण तु सूत्रम् एव इदं ज्ञापनाय आश्रितम्। भाष्यकारेण तत्र सद्ज्ञापनं कृतवती। गणपठित विप्रतिषेधानपेक्षया सर्वादिवार्तिके तु भाष्यम्। गणपठित प्रतिषेधानपेक्षया सर्वादिवार्तिके तु भाष्यम् अनुसर्जनात् इत्ययं योगः प्रत्याख्यायते। एवं रूपेण अत्र अनुसर्जनात् इति विषये अत्र कथनं वर्तते भाष्यकारस्य अग्रे प्रत्याख्यान विषये चर्चा अस्ति। अग्रे तावत् पुनः भाष्यकारस्य कथनमस्ति। कृतग्रहणे गतिकारक पूर्वस्यापि ग्रहणं भवति इति संघातात् उत्पत्तिर्भविष्यति। कृतग्रहणे गतिकारक पूर्वस्यापि ग्रहणं यथा भवति एवं संघातात् समुदायात् अपि कार्यसोत्पत्तिर्भविष्यति। अर्थात् ङीपादि कार्याणि स्युः इति चेत् उच्यते तस्मिन् विषये उच्यते कृतग्रहणे उच्यते न चैतत् कृतग्रहणम्। अर्थात कृतग्रहणे गतिकारक पूर्वस्यापि ग्रहणं भवति। अत्र तु कृतग्रहणं नास्ति, अतः तत्र तत्पूर्वस्य ग्रहणं कथं भवितुमर्हति। कृतग्रहणमेतत् कृदपि अण् तदा उच्यते कृतग्रहणे इत्युच्यते न चैतत् कृतग्रहणम्। अत्र कृतग्रहणं नास्ति, तदा उच्यते कृतग्रहणेन कृदपि अयम् अण् तद्धितोऽपि एवं तर्हि ईकारान्तेन समासः भविष्यति इति कथनस्य तात्पर्यं वर्तते। तात्पर्यं किमायत् यत् कुंभ शब्दस्य कार्यशब्देन अत्र उपपदसमासः भवति। तेन स्त्रीभ्यो ढक् इति च ज्ञाप्रातिपदिकात् तृतीयाधिकारात् स्त्रीप्रत्ययान्तात् समास प्रतिपादकात् ढक् विधास्यते। समासं विना स्त्री प्रत्ययान्तस्य प्रातिपदिकत्वस्य असंभवात् समासः स्त्री प्रत्ययान्तो गृह्यते। ज्ञावन्तेभ्यश्च सुपर्ण्यादिभ्यः ज्ञाप ग्रहणानुवृत्त्या भविष्यति। एवं रूपेण अत्र कैयटः प्रतिपादितवान् यदि ज्ञावन्तेभ्यः सुपर्णादिभ्यः ज्ञाप ग्रहणानुवृत्त्या अत्र भविष्यति। अर्थात् स्त्री प्रत्ययान्तः भविष्यति। समासं विनापि समासमन्त्रेण स्त्री प्रत्ययान्तस्य प्रातिपदिकस्य असंभवात् समासः स्त्री प्रत्ययान्तः गृह्यते। एवं अत्र विचारः भवति। अर्थात् स्त्री प्रत्ययान्तः यदा समस्त शब्दः स्यात् तदा अत्र कार्यं भवति। अग्रे तत्र विचारः भवति यद्येवं लभ्येत कृतं स्यात्। यद्येवं लभ्येत अर्थात् एवं बहुतः यः शब्दः गृह्यते तर्हि कृदन्तः सः गृहीतः स्यात्। तत्तु न लभ्यते तस्य प्राप्तिर्न भवितुमर्हति। उच्यते कथं न भवितुमर्हति। तदा भाष्यकारः प्रतिपादयति किं कारणम्। अत्र हि गतिकारकोपदानां कृद्भिः सह समासः भवति। अर्थात् गतिक उपपदानां कारकोपदानां कृदन्तैः शब्दैः समासः भवति। किन्तु समासे च कृते अवयवादित्वे समासे च कृते अवयवात् उत्पत्तिः प्राप्नोति। अवयवादिं कार्यं भवितुमर्हति। उच्यते अवयवात् उत्पत्तौ सत्यां वा को दोषः। एवं रूपेण अत्र चर्चा समागता यत् गतिकारोपदानकृद्भिः सह समासः भवति इति समास एव तावत् भवति। समासे च कृते अवयवात् उत्पत्तिः प्राप्नोति। तस्मिन् विषये भाष्यकारः वदति अवयवात् उत्पत्तौ सत्यां को दोषः। भवतु नाम अवयवात् उत्पत्तिः
ईपादिनं कः दोषः अत्र भवति तदुते कौम्भकारेयः न सिद्ध्यति कौम्भकारे इति शब्दः न सिद्ध्यति कवयं कथं न सिद्ध्येत् अवयवस्य वृद्धि स्वरौ समवायः एवं रूपेण अत्र सम्यक् विचारः भगवता भाष्यकारेण अत्र विहितः वर्तते अग्रे तावत् यस्मिन् विषये एव अत्र चर्चा जायते यत् प्रश्नः भवति यत् अवयवादुत्पत्तौ सत्यां कः दोषः यदा अवयवात् कार्यं भवति तर्हि अत्र कः दोषः जायते तत्रोच्यते कौम्भकारेयः न सिद्ध्यति अवयवस्य वृद्धिस्वरौ स्यात् अत्र कारणम् इत्थं भवति यत् कुंभं करोति या सा कुंभकारी अत्र अनन्तात् ङीप् कृते सति कुंभकारी इति रूपं भवति तदा कुंभकार्याः अपत्यं पुमान् इति विग्रहे अत्र स्त्रीभ्यति ढक् प्रत्ययः भवति ढकि सति कौम्भकारेयः इति रूपं सिद्ध्यति तस्य सिद्धि न स्यात् कथं कौम्भकारेयः इत्यत्र अवयवस्य वृद्धिस्वरौ स्यात् अत्र वृद्धि कस्य भवति आद्यचः वृद्धिर्भवति एवं स्वर विधानमपि तथैव भवति अत्र अवयवादपि कित् च इति सूत्रेण अत्र यतो ढक् प्रत्ययः कित् भवति तेन कित् स्वरस्य प्राप्तिः अवयवस्य भवति समुदायस्य न भवति तो तस्मात् अनुपसर्जनाधिकारः अतः अस अनुसर्जनात् इति अधिकारः करणीयः यद्यपि अत्र भाष्यदृष्ट्या तत्र अयं विषयः पूर्णतया स्पष्टः न भवति इति कृत्वा कैयटः इमं विषयं सम्यक्तया भाष्यास्यं प्रकाशयति कथयति च कैयटः अत्र चोदयन्ति कृत् तद्धित समासाश्च इत्यत्र कृत् ग्रहण परिभाषया कुंभकार शब्दस्य प्राग्व्यतिकत्वात् तथा एव ङीष् प्रत्ययः भविष्यति तत् अयुक्तम् कथम् अयुक्तम् अत्र अस्याः परिभाषायाः अनुस्थापनस्य पुंयोग सूत्रे प्रतिपादनात् अस्याः परिभाषायाः कृतग्रहणे गतिकारक पूर्वस्याः ग्रहणे तस्याः परिभाषायाः पुंयोग सूत्रे पुंयोगादाख्याम् इति सूत्रे तथा प्रतिपादनं वर्तते नन्येवपि कार शब्दात् ङीपि विहिते कुंभकारी शब्दादेव ढक् भविष्यति स्त्री प्रत्यय ग्रहणे तदादि नियमाभावात् इति प्रश्नः जातः तत् उच्यते तथा च परमकारीश गन्धी पुत्रः इत्यत्र संप्रसारणं भवति एवं तर्हि तदादि नियमाभावात् अत्र एवं तर्हि तदादि नियमा भाव नियम तत्र तदादि नियमा तत्र तदादि नियमा भावात् अनियमः प्रसज्येत तदादि नियमस्य अभावात् तत्र अनियमः प्रसज्येत तथा च कदाचित् कारी शब्दात् प्रत्ययः स्यात् कदाचित् कुंभकारी शब्दात् स्यात् यदा तु कुंभकारी शब्दात् स्यात् एव स्त्री प्रत्ययान्तः भवति न तु कारी शब्दः ततः प्रत्ययः भवति न कदाचित् नियमाभावात् ननु कदाचित् नियमाभावात् कारी शब्दोपि स्त्री प्रत्ययान्तो भवति ततोपि ढक् प्रत्ययः स्यात् इति अत्र प्रश्नः उत्थापितः तस्य उच्यते नैष दोषः नियम प्रतिषेधेन अधिकस्य तदन्तस्य कार्यं विधीयते यदा नियमस्य प्रतिषेधः भवति तदा अधिकस्य तदन्तस्य कार्यं विधीयते न तु न्यूनस्य अथवा स्त्री प्रत्यय तदा नियमाभावम् अनाश्रित कुंभकारी इति शब्दस्य प्रयोजनम् उक्तम् तात्पर्यं किमस्ति एतस्य विवेचनस्य यद्यपि अत्र तत्र महत् विवेचनं नागेशभट्टस्यापि वर्तते तस्य विवेचनं वयं करिष्यामः पूर्वं तत्र कैयट ग्रन्थः यः वर्तते तत्र कश्चन विचारः प्रवर्तते
अत्र कैयटः किं वाञ्छति, कैयटः कथयति अत्र कृत्तद्धि समासाति सूत्रेण कृतग्रहण परिभाषया कुंभकार शब्द से प्राकृतिकत्वं वर्तते। यतो कुंभकार शब्दः समस्त शब्दः वर्तते, तेन समासस्य प्राकृतिक संज्ञा भवति। ज्ञात प्राकृतिक इत्यस्य इत्यस्मात् केवलं प्राकृतिकात् इत्यस्य अधिकारस्य स्त्री प्रत्यय विधायकेषु सूत्रेषु अधिकारस्य सत्त्वात् प्राकृतिकात् एव तत्र ङि प्रत्ययः भवति। अस्याः परिभाषायाः अनुपस्थानस्य पुंयोग सूत्रे प्रतिपादनात् तत्र एवं विषये अत्र प्रश्नः भवति। यतो हि अत्र यदा कार शब्दात् अत्र ङीपि विहिते, यतो हि अत्र कारि इति भवति, यदा तदन्त विधिर् न भवति चेत् पृथग्रहणिकधिकारक पूर्वस्यापि ग्रहण इति परिभाषा अत्र न प्रवर्तते। योग विषये तस्याः परिभाषायाः विषये उक्तमस्ति। तर्हि कार शब्दादपि ङीपि विहितः भवेत्। तर्हि यथा कुंभकारी इति शब्दात् भवति तदा तथैव कारी शब्दात् कारी इति शब्दमादाय कारी शब्दादपि ढक् प्रत्ययः स्यात्। किन्तु अत्र यदा कृतग्रहणे तत्र स्त्री प्रत्यय प्रत्ययग्रहणे तदा तदन्तस्य ग्रहणम् इत्यस्यापि तत्र यदा केवलं तदन्तस्य ग्रहणम् इति उच्यते तदा कुमार तत्र असमस्तादपि कुंभकारी शब्दात् ढक् प्रत्ययः भविष्यति। कथं स्त्री प्रकरणे तदा नियमस्य अभावात् इति रीत्या अत्र केवलं कार शब्दादपि ङीपि विहिते कुंभकारी शब्दात् तत्र ढक् प्रत्ययः भवितुम् अर्हति स्त्री प्रत्यय ग्रहणे तदादि विधेये निषेधात्। तथा च परमकारीश गन्धी पुत्यत्र संप्रसारणं भवति। एवं तर्हि तदादि भावात् अनियमः प्रसज्येत। क्वचित् केवलं समस्तादपि स्यात्, केवलात् कारी शब्दादपि स्यात्, कदाचित् कारी शब्दात् प्रत्ययः स्यात्, कदाचित् कुंभकारी शब्दात् प्रत्ययः स्यात् इति अयं नियम अनियमः भवति। तत्र यदा तु कुंभकारी शब्दात् स्त्री प्रत्यान्तः भवति न तु कारी शब्दः ततः प्रत्ययः भवति, एवं रूपेण तत्र विप्रतिपत्तिः भवति। अत्रैव कश्चन तत्र तस्मिन् विषये एकः तत्र प्रश्नोऽपि उत्थापितः कैयटेन। कदाचित् नियमाभावात् कार्य शब्दोऽपि स्त्री प्रत्यान्तः भवति ततः ततोऽपि ढक् प्रत्ययः स्यात्। केवल कार्य शब्दात् ढक् कार्यः इति रूपं स्यात्। उच्यते अत्र दोषः न भवति। कथमिति चेत् यत् नियम प्रतिषेधन अधिकस्य तदन्तस्य कार्यं विधीयते, न्यूनस्य न भवति। तेन केवलं कार्यशब्दस्य तदन्तत्वेपि अत्र कुंभ विशिष्टस्यैव कार्यशब्दस्य ग्रहणं भवति। तेन ढक् प्रत्ययः कुंभकार्यशब्दादेव स्यात्, केवलं कार्यशब्दात् न स्यात् इति समाहितवान् एतस्मिन् विषये। अथवेत्यादिनापि उच्यते स्त्री प्रत्यये तदादि नियमाभावम् आश्रित्य अनाश्रित्य कुंभकारी इति शब्दस्य प्रयोजनम् अत्र कथितं वर्तते। अर्थात् भाष्यकारः यः कुंभकारी इति शब्दात् कुंभकारेयः न सिद्ध्यति इति अत्र उक्तवान्। अत्र तदादि नियम अभावम् अनाश्रित्य, अर्थात् स्त्री प्रत्यय चारुसर्जने नो इति नियम अनाश्रित्य अत्र कुंभकारी शब्दात् अत्र कुंभकारेयः इति प्रयोगः साधितः भाष्यकारेण अथवा इत्यादिना उक्तवान्। अथवा इति विषये एव अत्र उद्योतकारः नागेशभट्टः किञ्चित् अत्र स्वमतं प्रस्तौति। किं कथयति? तदाश्रयणे तु व्यर्थम् एव इति ध्वनितम्। अग्रे कथयति कुंभकर्मकोत्पत्त्यनुकूल क्रियाश्रय संबंधित्वे विवक्षिते सामान्योत्पत्त्यनुकूल क्रियाश्रय संबंधित्व विवक्षायाः अपि अनपायेन तस्यापि प्रथमोच्चरितत्वात् भवेदेव अव्यादुत्पत्तिः एकार्थी भावेपि इति कथनं नागेशभट्टस्य। केचित् इत्यादिना स कथयति कुंभकर्मोत्पत्त्यनुकूल क्रियाश्रय संबंधत्वे विवक्षते। कुंभकार इति शब्दस्य विवक्षा का भवति? कुंभकर्मकोत्पत्त्यनुकूल क्रियाश्रय इति कुंभकारः इति शब्दस्य
तात्पर्यं वर्तते। तादृशसम्बन्धित्वे विवक्ष्यते सामान्योत्पत्त्यनुकूल क्रियाश्रय संबंधित्व विवक्षायाः अपि तत्र तस्य अभावः न भवति। तस्यापि प्रथमोच्चरितत्वात् भवेदेव अव्ययादुत्पत्तिः एकार्थी भावे उत्पत्ति भवति। समुदायार्थेन एकार्थी भावे प्रधानावयवार्थे नापि तत्त्वस्य अर्थात् एकार्थी भावस्य दुर्वारत्वात् समुदायेन एकार्थी भावे प्रधानावयवार्थे नापि तस्य दुर्वारत्वात् ध्वनितं चेदं येन विधीति सूत्रे भाष्येऽपि तत्रैव इति निरूपितम्। सुबन्तत्वं तु न वचनेन निमित्तकोटो प्रविष्टम्। सुबन्तात् तद्धितोत्पत्ति विषयमादाय अत्र उच्यते सुबन्तत्वं तु न वचनेन निमित्तकोटो प्रविष्टम् किन्तु न्यायप्राप्तम् इति भाष्यस्य। तो न्यायप्राप्तं तत्र प्रातिपदिकात् इत्यस्य अधिकारः वर्तते। प्रातिपदिकादेव एते प्रत्ययः स्युः। तत्र वृद्धिदोषः प्रकृतोदाहरणस्य इष्ट एव। तत्र वृद्धि तत्र कार इत्यत्र स्यात्, का इत्यत्र स्यात्, कुंभ इत्यत्र कुकारस्य न स्यात्। तत्र वृद्धिदोषः अतः प्रकृतो उदाहरणस्य इष्ट एव। स्वरदोषो यदा कुंभकर्णे नियुक्ता कुंभं करोति तदा अणि नियुक्ते इत्यनेन पूर्वपदाद्युदात्तत्वं स्यात्। पूर्वपदम अत्र कुंभ इति वर्तते। तस्य कुकार घटकस्य उकारस्य अत्र उदात्तता स्यात्। अन्यथा तत्र प्रत्ययः तत्र प्रत्यांतस्य उदात्तता स्यात्। न च स्त्रियाम् इत्यस्य गृह्यमाणे विशेषणतः प्रागुतेन अनुपसर्जनादि व्यावर्त्या संभवेन ज्ञापितेपि कथं चरितार्थम् इति प्रश्नः अत्र सञ्जातः। स्त्रियाम् इति गृह्यमाणे विशेषणतायाः प्राक्कथनेन अनुसर इत्येतत् व्यावर्त्य असंभवेन ज्ञापितेऽपि कथं चारितार्थम् इति प्रश्नः। अनेन उच्यते अनेनैव स्त्रियाम् इत्यस्य तदन्त विशेषणता अपि ज्ञापनात्। अर्थात् अनेनैव स्त्रियाम् इत्यस्य तदन्त विशेषणता अपि ज्ञापिता भवति। तस्य ङी प्रकृति विशेषणता रूपेण अत्र स्वीकार्यं। तेन कुंभकार इति शब्दस्य विग्रहणं वर्तते स्वप्रकृत्यर्थेव तदर्थान्वयात्। एवं च बहुकुरुचरा इति व्यावर्त्यं प्रसिद्धम्। बहुकुरुचरा इत्यत्र किमस्ति? अत्र कुरुचर शब्दः टिदन्तः वर्तते। बहुकुरुचर इति शब्दः टिदन्तः नास्ति। अतः तत्र अनुसृजनात् इत्यस्य कथनात् तत्र कार्यं न भवति, अर्थात् ङीपादि कार्यं न भवति। तेन बहुकुरुचरा इत्येव जायते, बहुकुरुचरी इति न सिद्ध्यति। किंचेवम् आपिशला इत्येतत् व्यावर्त्यमेव। अनुसृजनात् इति तु गृह्यमाणे विशेषणम् एव। गृह्यमाणे विशेषणत्वेनैव अनुसृजन इत्यस्य ग्रहणं कर्तुं शक्यते। इत्थं व्याख्यानम् अत्र तत्र नागेशभट्टस्यापि अथवेत्यादि भाष्यम् अथवेत्यादि कैयड प्रतीकमादाय व्याख्यानं वर्तते। उभयोः व्याख्यानम् अतीव समीचीनं वर्तते। यतोहि समयोऽपि सञ्जातः, अतः तत्र एवं तत्र समयः सञ्जातः, किन्तु एतत् सूत्रस्य व्याख्यानम् अत्र एव सम्पद्यते इति कृत्वा अग्रेपि यः भाष्यग्रन्थः वर्तते तस्यापि प्रतिपादनं क्रियते। अग्रे तत्र वार्तिकमस्ति अनुपसर्जनाधिकारे जातेर्ङीषो विधाने सुपर्ण्या उपसंख्यानम्। अनुपसर्जनात् इति सूत्रस्य यः अधिकारः वर्तते तत्र अनुसर्जनाधिकारे जातेरस्त्री विषयाति सूत्रेण यद् ङीष विधानं भवति तेन सुपर्णी इति भवति। एवं सुवर्णत्व जाति विशिष्टा स्त्री सुपर्णी। अत्र सुपर्ण्या इत्युपसंख्यानं कर्तव्यम्। सुपर्ण्याः उपसंख्या अर्थात् सुपर्णी इति भवतु। सुपर्णी इत्यस्य व्याख्यानं करणीयम्। सुपर्णी इति शब्दस्य किं तात्पर्यं वर्तते? शोभनानि पर्णानि अस्याः इति अत्र बहुव्रीहि समासः। तर्हि सुपर्ण इति भवितव्यम्। यतोहि पर्णशब्दः अत्र उपसर्जनः वर्तते, ततः गीप् न प्राप्नोति। फलतः सृजनाधिकारे जातिवाचैव तत्र सुपर्णी इत्यस्य पृथक्तया उपसंख्यानं करणीयम्, अर्थात् व्याख्यानम् आश्रयणीयमिति तावत् पूर्वपक्षः वर्तते। एतस्मिन् विषये उच्यते न वा समासस्य अनुपसर्जनत्वात् जातिवाचकत्वात् च शब्दस्य सामान्येन ङीष विधानम् उच्यते न वा एष दोषः। कथं? किं कारणं? समासस्य अनुपसर्जनत्वात्। अत्र यः समासः वर्तते
तत्र समस्तः यः शब्दः सुपर्ण इति शब्दः वर्तते सः उपसर्जनः नास्ति। कथं? समासस्य अनुपसर्जनात् अत्र समासः तत्र समासः अनुपसर्जनः भवति। समासः अत्र अनुपसर्जनम् अनुपसर्जनं वर्तते तत्र समासः बहुव्रीहि समासः वर्तते। स च कीदृशः वर्तते? सुपर्ण शब्दः समस्तः शब्दः जातिवाचकः वर्तते। तो समासस्य अनुपसर्जनात् तस्य च जातिवाचकत्वात् शब्दस्य अर्थात् सुपर्ण शब्दस्य सामान्येन भविष्यति जातेरस्त्रि विषादयोपधाति सूत्रेणैव तदर्थं पृथक्तया वाक्यस्य परिकल्पनस्य आवश्यकता न वर्तते इति भाष्यतात्पर्यमस्ति। अग्रे तावत् भाष्यकथनमस्ति। कथं कृत्वा चोदितं कथं कृत्वा परिहारः बहुव्रीहि कृत्वा चोदितं तत्पुरुष इति कृत्वा परिहारः। अर्थात अत्र नास्ति उपसर्जनम अस्मिन् इति अनुपसर्जनम इति आश्रियमाणे पर्ण शब्दस्य उपसर्जनत्वात् अत्र ङीष् न स्यात् इति तत्र दोषः उत्पादितः अनुसर्जनात्यस्य। नास्ति उपसर्जनम अस्मिन् एवं बहुव्रीहि समासम् आश्रित्य अत्र दोषः दत्तः यत् अत्र सुपर्ण इत्यत्र दोषः। किन्तु अत्र न उपसर्जनम इति अनुसर्जनम एवं तत्पुरुष समासमादाय अत्र दोषः एतस्य तत्र वारितः समासस्य उपसर्जनत्वम् अनुपसर्जनत्वम् अत्र स्वीकृतं वर्तते। तेन सुपर्ण इति शब्दस्य अनुसर्जनत्वात् अत्र जातेरस्य विषादयोपधाति सूत्रेणैव अत्र कार्यं भवति। तेन सुपर्णी इति रूपं सिद्ध्यति। तदर्थम् अत्र न करणीयम्। अत्र बहुव्रीहि कृत्वा चोदितम् अर्थात् अनुसर्जनात् इत्यत्र अविद्यमानम् अनुपसर्जनम् यस्मिन् इति रूपेण बहुव्रीहि समासम् आदाय अनुसर्जनात् इत्यस्य सुपर्ण इत्यत्र दोषः दत्तः। न उपसर्जनम् इति अनुसर्जनम् इति कृत्वा अत्र दोषः परिहारः इति भाष्यस्य आशयः। एवं रूपेण अत्र अनेनैव सूत्रं व्याख्यानेन एतस्य अध्यायस्य पादस्य च प्रथमम् आह्निकं पूर्णं भवति। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।